विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्। ॐ यक्षराजाय विद्महे कुलस्य पुत्राय धीमहि तन्नो कुबेरः प्रचोदयात्।